श्रीसुक्त संस्कृत. हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीं मडपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये श्रीरमादेवी जुषतां कांसस्मिता हिरण्यप्राकारां मार्द्रा हिरण्यप्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखाः कीर्ति च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं मृत्युं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अबुधिं समृद्धिं च सर्वान् निर्णोदमि गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां कर्षिणीं ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाच्य सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् अपहस्त्रजन्तु स्निग्धानि चिक्लितवसमे गृहे नीचदेवी मातरं श्रियं वासय मे कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम् आवहत् आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम् आवह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्तु श्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनुहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं च प्रीत हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम् आवह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये श्रीरमादेवी जुषतां कांसस्मिता हिरण्यप्राकारां मातरां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्व वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखाः कीर्ति च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं मृत्युं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अबुधिं समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारां नित्यपुष्टां कर्षिणीं ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाच्य सत्यमसि महिष पशूनां रूपमन्नस्य मयि श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासयमि कुले मातरं पद्ममालिनीम् अपहस्रजन्तु स्निग्धानि चिक्लितवसमे गृहे नीचदेवी मातरं श्रियं वासयमि कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम् आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम् आवह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्तु श्वान विन्देयं पुरुषाणां यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमनुहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं च प्रीत हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम् आवह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मादेवी जुषतां कांसस्मिता हिरण्यप्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखाः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलं ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अबुधिं समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां कर्षिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमसि महि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासयमि कुले मातरं पद्ममालिनीम् अपहस्त्रजन्तु स्निग्धानि चिक्लितवसमे गृहे नीचदेवी मातरं
नीच देवीं मातरं श्रियं वासयमि कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदं आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्मवालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदं आवह ताम् आवह जातवेदो लक्ष्मीं वनपगामिनीं यस्यां हिरण्यं प्रभुदं गावो दासश्वान विन्देयं पुरुषाणः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वां सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत। हरि ओम हिरण्यवर्णामरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदमावह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभु विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यामस्ति नादप्रबोधिनीं श्रियं देवीमुप हवये श्रीर्महादेवी जुषतां काञ्चस्मिता हिरण्यप्राकारां मार्गां ज्वलन्ति तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोप हवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपदे अलक्ष्मीं विनश्यतां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पति सव वृक्षोथ बिल्वः तपस्तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखा कीर्तिच मणिना स प्रादुर्भूतोऽस्मि राष्ट्रैस्मिन् कीर्तिमृत्तिं ददातु मे क्षुत्पिपासाम्नां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्णां कर्षिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवै श्रियं मनसः काममाकुतिं वाचः सत्यमसि मयि पशूनां रूपमन्नस्य मयि श्रीशयदामिषा कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासयमि कुले मातरं पद्ममालिनीं अपसृजन्तु स्निग्धानि चिक्लितवस्मि गृहे नीचदेवी मातरं श्रियं वासयमि कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदं आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदं आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदं आवह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभुदं गावो दासश्वान विन्देयं पुरुषानः यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वां सुक्तं पञ्चदशर्चं च श्रीकाम सततं जपेत। हरि ओम हिरण्यवर्णामरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभुदं गावो यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यामस्ते नादप्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मादेवी जुषतां काञ्चुस्मिता प्राकार हिरण्यप्राकारां मातरां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपदे अलक्ष्मीं विनश्यतां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तव वृक्षोथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखा कीर्तिशमणिना सह प्रादुर्भूतोऽस्मि राष्ट्रैस्मिन् कीर्तिं वृत्तिं ददातु मे क्षुत्पिपासाम्नां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां कर्षिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमसि महि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासयमि कुले मातरं पद्ममालिनीम् अपहस्रजन्तु स्निग्धानि चिक्लितवसमि गृहे नीच देवीं मातरं श्रियं वासयमि कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदम् आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदम् आवह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभुदं गावो दासोश्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकाम सततं जपेत। हरि ओम हिरण्यवर्णामरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मादेवी जुषतां काञ्चुस्मिता हिरण्यप्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीं मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखा कीर्तिच मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृत्तिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वा निर्णोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां कर्षिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रेयं मनसः काममाकुतिं वाचः सत्य मनसः काममाकुतिं वाचः सत्यमसि महि पशूनां रूपमन्नस्य मयि श्रीशयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासयमि कुले मातरं पद्ममालिनीम् अपसृजन्तु स्निग्धानि चिक्लितवसमे गृहे नीच देवी मातरं श्रियं
नीच देवी मातरं श्रियं वासयिमे कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासो श्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्षं च श्रीकामः सततं जपेत हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वावृथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुप हवये श्रीर्मादेवी जुषतां कांसुस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोप हवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखाः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिराष्टेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोदयामि गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिष्यिणीम् ईश्वरीं सर्वभूतानां तामिहोप हवये श्रियं मनसः काममाकुतिं वाच्यः सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमः श्रियं वासयिमे कुले मातरं पद्ममालिनीम् अपहस्रजन्तु स्निग्धानि चिक्लितवसमे गृहे नीचदेवी मातरं श्रियं वासयिमे कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम् आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासो श्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्षं च श्रीकामः सततं जपेत हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मादेवी जुषतां कांसोऽस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखाः कीर्तिश्च मणिना सह प्रादुर्भूतो स्मिराष्टेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोदयामि गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां कर्षिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीशयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासयिमे कुले मातरं पद्ममालिनीम् अपहस्रजन्तु स्निग्धानि चिक्लितवसमे गृहे नीचदेवी मातरं श्रियं वासयिमे कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासो श्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहोयादाज्यमन्वहं सुक्तं पञ्चदशर्षं च श्रीकाम सततं जपेत हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मादेवी जुषतां कांसुस्मिता हिरण्यप्राकारां माद्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखाः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिराष्टेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोदयामि गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां कर्षिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं चन्द्रा मनसः काममाकुतिं वाच सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीः शयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासयिमे कुले मातरं पद्ममालिनीम् अपहस्रजन्तु स्निग्धानि चिक्लितवसमे गृहे नीचदेवी मातरं श्रियं वासयिमे कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं
प्रभुतं गावो दासो श्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुः यादाज्य मन्वहं सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत। हरि ओम हिरण्यवर्णां हरिणे हरि ओम हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुप हवये श्रीर्मा देवी जुषतां काञ्चुस्मिता हिरण्य प्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोप हवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षत बिल्वा तस्य फलानि तपसा नुदन्तु मायान्तर आयाश्च बाह्या अलक्ष्मी उपैतु मां देवसखा कीर्तिश मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षोत्पिपासामनां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां कर्षिणीम् ईश्वरीं सर्वभूतानां तामिहोपावये श्रियं मनसः काममाकुतिं वाच सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासयमि कुले मातरं पद्मवादिनीम् आपहस्त्रजन्तु स्निग्धानि चिक्लितवस्मे गृहे नीचदेवीं मातरं श्रियं वासयमि कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदम् आवह आर्द्रा पुष्करिणीं पुष्टिं पिङ्गलां पद्मवालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम् आवह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासो श्वानं विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहो यादाज्यमन्वहं सुक्तं पञ्चदशर्चं च श्रीकाम सततं जपेत। हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषतां कांसुस्मिता हिरण्यप्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखाः कीर्तिश्च मणिना सह प्रादुर्भूतो स्मिराष्टेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामरां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां कर्षिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासयमि कुले मातरं पद्ममालिनीम् आपस्त्रजन्तु स्निग्धानि चिक्लितवसमे गृहे नीच देवी मातरं श्रियं वासयमि कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासो श्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहो यादाज्यमन्वहं सुक्तं पञ्चदशर्चं च श्रीकाम सततं जपेत। हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषतां कांसुस्मिता हिरण्यप्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखाः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामनां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां कर्षिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसा काममाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः
कर्दमेन प्रजाभूता मयि संभव कर्दम श्रियं वासयमि कुले मातरं पद्ममालिनीम् आपः स्रजन्तु स्निग्धानि चिक्लित वसमि गृहे नीच देवी मातरं श्रियं वासयमि कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्मवालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीं मल्पगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासुश्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथ प्रबोधिनीं श्रियं देवीमुपहवे हवये श्रीर्मा देवी जुषतां कांसुस्मिता हिरण्यप्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां गृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखाः कीर्ति च मणिना सह प्रादुर्भूतो स्मेराष्टेस्मिन् कीर्तिमृत्युं ददातु मे क्षुत्पिपासामरां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां कर्षिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकोतिं वाचः सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि संभव कर्दम श्रियं वासयमि कुले मातरं पद्ममालिनीम् आपः स्रजन्तु स्निग्धानि चिक्लित वसमि गृहे नीचदेवी मातरं श्रियं वासयमि कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासोश्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषतां कांसुस्मिता हिरण्यप्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखाः कीर्तिश्च मणिना सह प्रादुर्भूतो स्मेराष्टेस्मिन् कीर्तिमृत्युं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां कर्षिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि संभव कर्दम श्रियं वासयमि कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लित वसमि गृहे नीच देवीं मातरं श्रियं वासयमि कुले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रबुद्धं गावो दासोश्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषतां कांसुस्मिता हिरण्यप्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखाः कीर्तिश्च मणिना सह प्रादुर्भूतो स्मेराष्टेस्मिन् कीर्तिमृत्युं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजाभूता मयि संभव कर्दम
श्रियं वासयमि कूले मातरं पद्ममालिनीम् आपः स्रजन्तु स्निग्धानि चिक्लितवसमे गृहे नीच देवी मातरं श्रियं वासयमि कूले आर्द्रायः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्तुष्वान् विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयाताच्च मन्वहं सुक्तं पञ्चदशर्चं च श्रीकाम सततं जपेत. हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहवये श्रीर्मा देवी जुषताम् कांसोस्मिता हिरण्यप्राकारां मार्द्रां ज्वलन्ती तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्राप्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत्थ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखाः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृत्युं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वा निर्णोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियं मनसः काममाकुतिं वाच सत्यमशिमहि पशूनां रूपमन्नस्य मयि श्रीः श्रेयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रेयं वासय मे कुले मातरं पद्ममालिनीम् आपः स्त्रजन्तु स्निग्धानि चिक्लित वसमे गृहे नीच देवी मातरं श्रियं वासय मे कुले आर्द्रा यः कारिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रबुधं गावो दासोश्वान विन्देयं पुरुषानहं यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत. फलश्रुती पद्मानने पद्मऊरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यमलभाम्यहम् अश्वदायै गोदायै धनदायै महाधने धनं मे लभतां देवी सर्वकामांश्च देहि मे पद्मानने पद्मवि पद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्ममयी सन्निधत्स्व पुत्रं पौत्रं धनं धान्यं हस्त्यश्वादिगवे रथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनम् अग्निर धनं वायुर धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे वैनतेय सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यम ददातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत सरसीज नीलये सरोजहस्ते धवलतरां शुक्रगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूति करि प्रसीद मह्यम् विष्णुपत्नीं क्षमां देवी माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवी नमाम्यच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमाविधात शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम्.